श्रीलक्ष्मी नृसिंहृदयस्तोत्रम्। ॐ अस्य श्रीलक्ष्मी नृसिंहृदय महामन्त्रस्य प्रह्लाद ऋषिः श्रीलक्ष्मी नृसिंहो देवता अनुष्टुप् छन्दः मम ईशिप्तार्थसिद्ध्यर्थे पाठे विनियोगः करन्यासः। ॐ श्रीलक्ष्मी नृसिंहाय अंगुष्ठाभ्यां नमः। ॐ वज्रनखाय तर्जनीभ्यां नमः। ॐ महारूपाय मध्यमाभ्यां नमः। ॐ सर्वतोमुखाय अनामिकाभ्यां नमः। ॐ भीषणाय कनिष्ठिकाभ्यां नमः। ॐ वीराय करतलकरपृष्ठाभ्यां नमः। हृदयन्यासः। ॐ श्रीलक्ष्मी नृसिंहाय हृदयाय नमः। ॐ वज्रनखाय शिरसे स्वाहा। ॐ महारूपाय शिखायै वसट। ॐ सर्वतोमुखाय कवचाय हुम्। ॐ भीषणाय नेत्रत्राय वसट। ॐ वीराय अस्त्राय फट्। अथ ध्यानम्। ॐ सत्यं ज्ञानेन्द्रियसुखं क्षीराम्भोनिधिमध्यगम् योगारूढं प्रसन्नास्यं नानाभरणभूषितम् महाचक्रं महाविष्णुं त्रिनेत्रं च पिनाकिनं श्वेताहिवासं श्वेतांगं सूर्यचन्द्रार्धिपार्श्वगम् श्रीनृसिंह परं ब्रह्म श्रीनृसिंह परः शिवः नृसिंह परमो विष्णु नृसिंह सर्वदेवता नृशब्देनोच्यते जीव सिंहशब्देन च स्वर तयोरैक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति नृसिंहादेव जायन्ते लोकाः स्थावरजङ्गमा नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च नृसिंहो विश्वमुत्पाद्य प्रविश्य तदन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ते नृसिंहात् परमं नास्ति नृसिंह कुलदेवतं नृसिंह भक्त्या ये लोके ते ज्ञानिन्मितारिता विरक्ता दयया युक्ता सर्वभूतसमीक्षणा नस्तसंसारयोगेन नृसिंह प्राप्नुवन्ति ते माहात्म्यं यस्य सर्वेऽपि वदन्ति निगमागमा नृसिंह सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगतां हेतु बहिर्याय अवलम्बनः मायया वेदितात्मा च सुदर्शन समाक्षरः वासुदेव मयातीतो नारायण समप्रभ निर्मलो निरहंकारो निर्माल्यो यो निरञ्जनः सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपी च चराचरनियामक सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः केचिन्मूढा वदन्येव मवतारमनीश्वरम् नृसिंह परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् भवेत् सर्वं नृसिंह एवेति
संग्रहात्मा सुदुर्लभ नारसिंह परम देव नारसिंहो जगद्गुरुः नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति। ओंकारेभ्यश्च पूतात्मा ओंकारेकप्रबोधितः ओंकारो मन्त्रराजश्च लोके मोक्षप्रदायकः नृसिंह भक्ताये लोके निर्भया निर्विकारका तेषां दर्शनमात्रेण सर्वपापै प्रमुच्यते। सकारो जीववाची स्यात् दिकारः परमेश्वरः हकाराकारयोरैक्यं महावाक्यं ततो भवेत्। ओंकारजा प्रेतमुक्ति काश्यां मरणं तथा नृसिंह स्मरणादेव मुक्तिर्भवति नान्यथा। तस्मात् सर्वप्रयत्नेन मन्त्रराजमिति ध्रुवं सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं निहरौ हरौ श्रीरामतापनीयश्च गोपालस्यापि तापिनः नृसिंहतापनीयस्य कलां नार्हति षोडशीं श्रीमन्मन्त्रमहाराज नृसिंहस्य प्रसादतः। श्रीनृसिंहो नमस्तुभ्यं श्रीनृसिंह प्रसीद मे नृसिंहो भगवान् माता श्रीनृसिंह पिता मम नृसिंहो मम पुत्रस्य नरकात्रायते यतः सर्वदेवात्मको यश्च नृसिंह परिकीर्तितः। अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः शृण्वत्यस्य कर्णे यावती तृप्तिरिष्यते पितॄणां तावती प्रीति मन्त्रराजस्य जायते अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं ततो लक्ष्मीनृसिंहस्य भक्तिमात्रावगोचरं सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै नृसिंह स्मरणाल्लोके तारकं भवतारकम् अपार भववाराब्धो सततं पततां नृणां नृसिंह मन्त्रराजोऽयं भाविको भाष्यते बुधै यमपासेन बद्धानां पङ्गुवै तिष्ठतां नृणां नृसिंह मन्त्रराजोऽयं ऋषयः परिकीर्तितः भवसर्पेण दृष्टाणां विवेकगतचेतसां नृसिंह मन्त्रराजोऽयं गारुडो मन्त्र उच्यते अज्ञानतमसां नृणा मन्दवद्भ्रान्तचक्षुषां नृसिंह मन्त्रराजोऽयं प्रियासं परिकीर्तितः तापत्रयाग्निदग्धानां छाया संशयमिच्छतां नृसिंह मन्त्रराजस्य भक्तमानसपञ्जरं नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरम् वेदान्तवनमध्यस्था हरिणी मृगयिष्यते नृसिंह नीलमेघस्य सन्दर्शनविशेषता मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम् अन्यत्र निर्गतावाला मातरं परिलोकयः यथा यथा हि तुष्यन्ते नृसिंहावलोकनात्
श्रीमन्नृसिंहपादाब्जं नत्वा रङ्गप्रवेशिता मदीयबुद्धिवनिता नटी नित्यति सुन्दरी श्रीमन्नृसिंहपादाब्ज मधु पीत्वा मदोन्मदः मदीया बुद्धिमालोक्य मूढा निन्दन्ति माधवम् श्रीमन्नृसिंहपादाब्ज रेणुं विदुषुभक्षणम् मदीयचितहंसोऽयं मनोवंश न याति मे श्रीनृसिंह पिता मह्यं माता च नरकेसरी वर्तते ता भुवो नित्यं रोवहं परियामि वै सत्यं सत्यं पुनः सत्यं नृसिंह शरणं मम अहो भाग्यं नारसिंहो गतिर्मम श्रीमन्नृसिंहपादाब्ज द्वन्द्वं मे हृदये सदा वर्ततां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंहो तुष्टो भक्तोऽयं भुक्तिमुक्तिं प्रयच्छति नृसिंह हृदयं यस्तु पठे नित्यं समाहितः नृसिंहत्वं समाप्नोति नृसिंह सम्प्रसीदति त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत् यं यं चिन्तते कामं तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गितम् श्रीनृसिंह परं ब्रह्म श्रीनृसिंह परः शिवः नृसिंह परमो विष्णु नृसिंह सर्वदेवता नृशब्देनोच्यते जीव सिंहशब्देन च स्वर तयोरैक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति नृसिंहदेव जायन्ते लोकाः स्थावरजङ्गमा नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च नृसिंहो विश्वमुत्पाद्य प्रविश्य तदन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ते नृसिंहात् परमं नास्ति नृसिंह कुलदेवतं नृसिंह भक्त्या ये लोके ते ज्ञानिन्मितारिता विरक्ता दयया युक्ता सर्वभूतसमीक्षणा नस्तसंसारयोगेन नृसिंह प्राप्नुवन्ति ते माहात्म्यं यस्य सर्वेऽपि वदन्ति निगमागमा नृसिंह सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगतां हेतु बहिर्याय अवलम्बनः मायया वेदितात्मा च सुदर्शन समाक्षरः वासुदेव मयातीतो नारायण समप्रभ निर्मलो निरहंकारो निर्माल्यो यो निरञ्जनः सर्वेषां चापि भूतानां हृदयाम्भुजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपी च चराचरनियामक सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः केचिन्मूढा वदन्येव मवतारमनीश्वरम् नृसिंह परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् भवेत् सर्वं नृसिंह एवेति संग्रहात्मा सुदुर्लभ
नारसिंह परं देव नारसिंहो जगद्गुरुः नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति। ओंकारेभ्यश्च पूतात्मा ओंकारेकप्रबोधितः ओंकारो मन्त्रराजश्च लोके मोक्षप्रदायकः। नृसिंह भक्ताये लोके निर्भया निर्विकारका तेषां दर्शनमात्रेण सर्वपापै प्रमुच्यते। सकारो जीववाची स्यात् दिकारः परमेश्वरः हकाराकारयोरैक्यं महावाक्यं ततो भवेत्। ओंकारजा प्रेतमुक्ति काश्यां मरणं तथा नृसिंह स्मरणादेव मुक्तिर्भवति नान्यथा। तस्मात् सर्वप्रयत्नेन मन्त्रराजमिति ध्रुवम् सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं निहरौ हरौ। श्रीरामतापनीयश्च गोपालस्यापि तापिनः नृसिंहतापनीयस्य कलां नार्हति षोडशीं। श्रीमन्मन्त्रमहाराज नृसिंहस्य प्रसादतः। श्रीनृसिंहो नमस्तुभ्यं श्रीनृसिंह प्रसीद मे। नृसिंहो भगवान् माता श्रीनृसिंह पिता मम। नृसिंहो मम पुत्रस्य नरकात्रायते यतः सर्वदेवात्मको यश्च नृसिंह परिकीर्तितः। अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः। शृण्वत्यस्य कर्णे यावती तृप्तिरिष्यते पितॄणां तावती प्रीति मन्त्रराजस्य जायते। अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं ततो लक्ष्मी नृसिंहस्य भक्तिमात्रावगोचरम्। सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै नृसिंह स्मरणाल्लोके तारकं भवतारकम्। अपार भववाराब्धो सततं पततां नृणां नृसिंह मन्त्रराजोऽयं भाविको भाष्यते बुधै। यमपाशेन बद्धानां पङ्गुवै तिष्ठतां नृणां नृसिंह मन्त्रराजोऽयं ऋषयः परिकीर्तितः। भवसर्पेण दृष्टाणां विवेकगतचेतसां नृसिंह मन्त्रराजोऽयं गारुडो मन्त्र उच्यते। अज्ञानतमसां नृणा मन्दवद्भ्रान्तचक्षुषां नृसिंह मन्त्रराजोऽयं प्रियासं परिकीर्तितः। तापत्रयाग्निदग्धानां छाया संशयमिच्छतां नृसिंह मन्त्रराजस्य भक्तमानसपञ्जरम्। नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरम्। वेदान्तवनमध्यस्था हरिणी मृगयिष्यते नृसिंह नीलमेघस्य सन्दर्शनविशेषता। मयूरा भक्तिमन्तस्य नृत्यन्ति प्रीतिपूर्वकम्। अन्यत्र निर्गता बाला मातरं परिलोकयः। यथा यथा हि तुष्यन्ते नृसिंहावलोकनात् श्रीमन्नृसिंहपादाब्जं
नत्वा रङ्गप्रवेशिता मदीय बुद्धिवनिता नटे नित्यति सुन्दरी श्रीमन्नृसिंहपादाब्ज मधु पीत्वा मदोन्मदः मदीया बुद्धिमालोक्य मूढा निन्दन्ति माधवम् श्रीमन्नृसिंहपादाब्ज रेणुं विदुषुभक्षणम् मदीयचितहंसोऽयं मनोवंस्य न याति मे श्रीनृसिंह पिता मह्यं माता च नरकेसरी वर्तते ता भुवो नित्यं रोवहं परियामि वै सत्यं सत्यं पुनः सत्यं नृसिंह शरणं मम अहो भाग्यं नारसिंहो गतिर्मम श्रीमन्नृसिंहपादाब्ज द्वन्द्वं मे हृदये सदा वर्ततां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंहो तुष्टो भक्तोऽयं भुक्तिमुक्तिं प्रयच्छति नृसिंह हृदयं यस्तु पठे नित्यं समाहितः नृसिंहत्वं समाप्नोति नृसिंह सम्प्रसीदति त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत् यं यं चिन्तते कामं तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गितम् श्रीनृसिंह परं ब्रह्म श्रीनृसिंह परः शिवः नृसिंह परमो विष्णु नृसिंह सर्वदेवता नृशब्देनोच्यते जीव सिंहशब्देन च स्वर तयोरैक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति नृसिंहदेव जायन्ते लोकाः स्थावरजङ्गमा नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च नृसिंहो विश्वमुत्पाद्य प्रविश्य तदन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ते नृसिंहात् परमं नास्ति नृसिंह कुलदेवतं नृसिंह भक्त्या ये लोके ते ज्ञानिन्मितारिता विरक्ता दयया युक्ता सर्वभूतसमीक्षणा नस्तसंसारयोगेन नृसिंह प्राप्नुवन्ति ते माहात्म्यं यस्य सर्वेऽपि वदन्ति निगमागमा नृसिंह सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगतां हेतु बहिर्याया अवलम्बनः मायया वेदितात्मा च सुदर्शन समाक्षरः वासुदेव मयातीतो नारायण समप्रभ निर्मलो निरहंकारो निर्माल्यो यो निरञ्जनः सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपी च चराचरनियामक सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः केचिन्मूढा वदन्येव मवतारमनीश्वरम् नृसिंह परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् भवेत् सर्वं नृसिंह एवेति संग्रहात्मा सुदुर्लभ नारसिंह परं देव
नारसिंहो जगद्गुरुः नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति। ओंकारेभ्यश्च पूतात्मा ओंकारेकप्रबोधितः ओंकारो मन्त्रराजश्च लोके मोक्षप्रदायकः। नृसिंह भक्ताये लोके निर्भया निर्विकारका तेषां दर्शनमात्रेण सर्वपापैः प्रमुच्यते। सकारो जीववाची स्यात् दिकारः परमेश्वरः हकाराकारयोरैक्यं महावाक्यं ततो भवेत्। ओंकारजा प्रेतमुक्ति काश्यां मरणं तथा नृसिंह स्मरणादेव मुक्तिर्भवति नान्यथा। तस्मात् सर्वप्रयत्नेन मन्त्रराजमिति ध्रुवं सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं निहरौ हरौ श्रीरामतापनीयस्य गोपालस्यापि तापिनः नृसिंहतापनीयस्य कलां नार्हति षोडशीं श्रीमन्मन्त्रमहाराज नृसिंहस्य प्रसादतः। श्रीनृसिंहो नमस्तुभ्यं श्रीनृसिंह प्रसीद मे। नृसिंहो भगवान् माता श्रीनृसिंह पिता मम। नृसिंहो मम पुत्रस्य नरकात्रायते यतः सर्वदेवात्मको यश्च नृसिंह परिकीर्तितः। अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः। शृण्वत्यस्य कर्णे यावती तृप्तिरिष्यते पितॄणां तावती प्रीति मन्त्रराजस्य जायते। अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं ततो लक्ष्मीनृसिंहस्य भक्तिमात्रावगोचरं। सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै नृसिंह स्मरणाल्लोके तारकं भवतारकम्। अपार भववाराब्धो सततं पततां नृणां। नृसिंह मन्त्रराजोऽयं भाविको भाष्यते बुधै यमपाशेन बद्धानां पङ्गुवै तिष्ठतां नृणाम्। नृसिंह मन्त्रराजोऽयं ऋषयः परिकीर्तितः भवसर्पेण दृष्टाणां विवेकगतचेतसां। नृसिंह मन्त्रराजोऽयं गारुडो मन्त्र उच्यते अज्ञानतमसां नृणा मन्दवद्भ्रान्तचक्षुषां। नृसिंह मन्त्रराजोऽयं प्रियासं परिकीर्तितः तापत्रयाग्निदग्धानां छाया संशयमिच्छतां। नृसिंह मन्त्रराजस्य भक्तमानसपञ्जरं नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरम्। वेदान्तवनमध्यस्था हरिणी मृगयिष्यते नृसिंह नीलमेघस्य सन्दर्शनविशेषता। मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम् अन्यत्र निर्गता बाला मातरं परिलोकयः। यथा यथा हि तुष्यन्ते नृसिंहावलोकनात् श्रीमन्नृसिंहपादाब्जं नत्वा रङ्गप्रवेशिता
मदीय बुद्धिवनिता नटे नित्यति सुन्दरी श्रीमन्नृसिंहपादाब्ज मधु पीत्वा मदोन्मदः मदीया बुद्धिमालोक्य मूढा निन्दन्ति माधवम् श्रीमन्नृसिंहपादाब्ज रेणुं विदुषुभक्षणम् मदीय चितहंसोऽयं मनोवंस्य न याति मे श्रीनृसिंह पिता मह्यं माता च नरकेसरी वर्तते ता भुवो नित्यं रोवहं परियामि वै सत्यं सत्यं पुनः सत्यं नृसिंह शरणं मम अहो भाग्यं नारसिंहो गतिर्मम श्रीमन्नृसिंहपादाब्ज द्वन्द्वं मे हृदये सदा वर्ततां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंहो तुष्टो भक्तोऽयं भुक्तिमुक्तिं प्रयच्छति नृसिंह हृदयं यस्तु पठे नित्यं समाहितः नृसिंहत्वं समाप्नोति नृसिंह सम्प्रसीदति त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत् यं यं चिन्तते कामं तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गितम् श्रीभविष्योत्तरपुराणे प्रह्लादकथितं श्रीलक्ष्मी नृसिंहहृदयस्तोत्रम् श्रीलक्ष्म्यार्पणमस्तु। ॐ श्रीलक्ष्म्यै नमः।